श्री दुर्गादेव्यै नमः। क्षमा प्रार्थना। अपराध शास्त्राणि क्रियन्ते अहर्निशं मया दासोऽमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्ण तदस्तु मे। अपराध शतं कृत्वा जगदम्बेति चोचरे जां गतिं समाप्नोति न तं ब्रह्मादयः सुराः। सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीं मनकम्प्योऽहं यतक्षस्तथा कुरु। अज्ञानाद् विस्मृते भ्रान्त्या जन्नूनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मातः सच्चिदानंद विग्रहे गृहाञ्चर्म मां प्रीत्वा प्रसीद परमेश्वरी। गुज्जाति गुज्ज गोपति त्वं गृहानस्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। श्री दुर्गार्पणमस्तु। श्री दुर्गार्पणमस्तु। श्री दुर्गार्पणमस्तु।